सहना भवतु। ॐ सहना भवतु। ॐ सहना भवतु। सहनौ भुनक्तु सहनौ भुनक्तु। सहनौ भुनक्तु। सह वीर्यङ्करवावहै सह वीर्यङ्करवावहै। सह वीर्यङ्करवावहै। तेजस्विनावधीतमस्तु मा विद्विषावहै। तेजस्विनावधीतमस्तु मा विद्विषावहै। तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ शान्ति शान्ति शान्तिः। ॐ शान्ति शान्ति शान्तिः। भृगुर्वै वारुणिः भृगुर्वै वारुणिः। भृगुर्वै वारुणिः। वरुणं पितरमुपससार वरुणं पितरमुपससार। वरुणं पितरमुपससार। अधीहि भगवो ब्रह्मेति अधीहि भगवो ब्रह्मेति अधीहि भगवो ब्रह्मेति तस्मा एतत् प्रोवाच तस्मा एतत् प्रोवाच तस्मा एतत् प्रोवाच अन्नं प्राणं चक्षुश्रोत्रं मनोवाचमिति अन्नं प्राणं चक्षुश्रोत्रं मनोवाचमिति अन्नं प्राणं चक्षुश्रोत्रं मनोवाचमिति तगुंहोवाच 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 यतो वा इमानि भूतानि जायन्ते यतो वा इमानि भूतानि जायन्ते यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति येन जातानि जीवन्ति। येन जातानि जीवन्ति यत्प्रयन्त्यभिसंविशन्ति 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 तद्विजिज्ञासस्व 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 तद्ब्रह्मेति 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 सतपोतप्यत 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 सतपस्तप्त्वा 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 अन्नं ब्रह्मेति व्यजानात् अन्नं ब्रह्मेति व्यजानात् अन्नं ब्रह्मेति व्यजानात् अन्नाद्येव खल्विमानि भूतानि जायन्ते अन्नाद्येव खल्विमानि भूतानि जायन्ते अन्नाद्येव खल्विमानि भूतानि जायन्ते अन्नेन जातानि जीवन्ति अन्नेन जातानि जीवन्ति अन्नेन जातानि जीवन्ति अन्नं प्रयन्त्यभिसंविशन्तीति अन्नं प्रयन्त्यभिसंविशन्तीति अन्नं प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय तद्विज्ञाय तद्विज्ञाय
पुनरेव वरुणं पितरमुपससार पुनरेव वरुणं पितरमुपससार पुनरेव वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति अधीहि भगवो ब्रह्मेति अधीहि भगवो ब्रह्मेति तगुंहोवाच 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 तपसा ब्रह्म विजिज्ञासस्व तपसा ब्रह्म विजिज्ञासस्व तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति तपो ब्रह्मेति तपो ब्रह्मेति स तपोतप्यत स तपोतप्यत स तपोतप्यत स तपस्तप्त्वा स तपस्तप्त्वा स तपस्तप्त्वा प्राणो ब्रह्मेत्यव्यजानात् प्राणो ब्रह्मेति व्यजानात् प्राणो ब्रह्मेति व्यजानात् प्राणाद्येव खल्विमानि भूतानि जायन्ते प्राणाद्येव खल्विमानि भूतानि जायन्ते प्राणाद्येव खल्विमानि भूतानि जायन्ते प्राणेन जातानि जीवन्ति प्राणेन जातानि जीवन्ते प्राणेन जातानि जीवन्ते प्राणं प्रयन्त्यभिसंविशन्तीति प्राणं प्रयन्त्यभिसंविशन्तेते प्राणं प्रयन्त्यभिसंविशन्तेते तद्विज्ञाय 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 पुनरेव वरुणं पितरमुपससार पुनरेव वरुणं पितरमुपससार पुनरेव वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति अधीहि भगवो ब्रह्मेति अधीहि भगवो ब्रह्मेति तगुंहोवाच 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 तपसा ब्रह्म विजिज्ञासस्व तपसा ब्रह्म विजिज्ञासस्व तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति तपो ब्रह्मेति तपो ब्रह्मेति स तपोतप्यत स तपोतप्यत स तपोतप्यत स तपस्तप्त्वा स तपस्तप्त्वा स तपस्तप्त्वा मनो ब्रह्मेत्यव्यजानात् मनो ब्रह्मेति व्यजानात् मनो ब्रह्मेति व्यजानात् मनसो ह्येव खल्विमानि भूतानि जायन्ते मनसो ह्येव खल्विमानि भूतानि जायन्ते मनसो ह्येव खल्विमानि भूतानि जायन्ते मनसा जातानि जीवन्ति मनसा जातानि जीवन्ते मनसा जातानि जीवन्ते मनः प्रयन्त्यभिसंविशन्तीति मनः प्रयन्त्यभिसंविशन्तीति मनः प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय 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 पुनरेव वरुणं पितरमुपससार पुनरेव वरुणं पितरमुपससार पुनरेव वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति अधीहि भगवो ब्रह्मेति
अधीहि भगवो ब्रह्मेति तगुंहोवाच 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 तपसा ब्रह्म विजिज्ञासस्व तपसा ब्रह्म विजिज्ञासस्व तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति तपो ब्रह्मेति तपो ब्रह्मेति स तपोतप्यत स तपोतप्यत स तपोतप्यत स तपस्तत्वा स तपस्तत्वा स तपस्तत्वा विज्ञानं ब्रह्मेति व्यजानात् विज्ञानं ब्रह्मेति व्यजानात् विज्ञानं ब्रह्मेति व्यजानात् विज्ञानाध्येव खल्विमानि भूतानि जायन्ते विज्ञानाध्येव खल्विमानि भूतानि जायन्ते विज्ञानाध्येव खल्विमानि भूतानि जायन्ते विज्ञानेन जातानि जीवन्ति विज्ञानेन जातानि जीवन्ते विज्ञानेन जातानि जीवन्ते विज्ञानं प्रयन्त्यभिसंविशन्तीति विज्ञानं प्रयन्त्यभिसंविशन्तीति विज्ञानं प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय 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 पुनरेव वरुणं पितरमुपससार पुनरेव वरुणं पितरमुपससार पुनरेव वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति अधीहि भगवो ब्रह्मेति अधीहि भगवो ब्रह्मेति तगुंहोवाच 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 तपसा ब्रह्म विजिज्ञासस्व तपसा ब्रह्म विजिज्ञासस्व तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति तपो ब्रह्मेति तपो ब्रह्मेति स तपोतप्यत स तपोतप्यत स तपोतप्यत स तपस्तत्वा स तपस्तत्वा स तपस्तत्वा आनन्दो ब्रह्मेति व्यजानात् आनन्दो ब्रह्मेति व्यजानात् आनन्दो ब्रह्मेति व्यजानात् आनन्दाध्येव खल्विमानि भूतानि जायन्ते आनन्दाध्येव खल्विमानि भूतानि जायन्ते आनन्दाध्येव खल्विमानि भूतानि जायन्ते आनन्देन जातानि जीवन्ति आनन्देन जातानि जीवन्ति आनन्देन जातानि जीवन्ति आनन्दं प्रयन्त्यभिसंविशन्तीति आनन्दं प्रयन्त्यभिसंविशन्तीति आनन्दं प्रयन्त्यभिसंविशन्तीति सैषा भार्गवीवारुणी विद्या सैषा भार्गवीवारुणी विद्या सैषा भार्गवीवारुणी विद्या परमे व्योमन् प्रतिष्ठिता परमे व्योमन् प्रतिष्ठिता परमे व्योमन् प्रतिष्ठिता य एवं वेद प्रतितिष्ठति य एवं वेद प्रतितिष्ठति य एवं वेद प्रतितिष्ठति
अन्नवानन्नादो भवति अन्नवानन्नादो भवति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या महान् कीर्त्या महान् कीर्त्या अन्नन्ननिन्द्यात् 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 तद्व्रतम् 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 प्राणो वा अन्नम् प्राणो वा अन्नम् प्राणो वा अन्नम् शरीरमन्नादम् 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 प्राणे शरीरं प्रतिष्ठितम् प्राणे शरीरं प्रतिष्ठितम् प्राणे शरीरं प्रतिष्ठितम् शरीरे प्राणः प्रतिष्ठितः शरीरे प्राणः प्रतिष्ठितः शरीरे प्राणः प्रतिष्ठितः तदेतदन्नमन्ये प्रतिष्ठितम् तदेतदन्नमन्ये प्रतिष्ठितम् तदेतदन्नमन्ये प्रतिष्ठितम् स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतितिष्ठति स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतितिष्ठति स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतितिष्ठति अन्नवानन्नादो भवति अन्नवानन्नादो भवति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या महान् कीर्त्या महान् कीर्त्या अन्नन्नपरिचक्षीत अन्नन्नपरिचक्षेत अन्नन्नपरिचक्षेत तद्व्रतम् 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 आपो वा अन्नम् आपो वा अन्नम् आपो वा अन्नम् ज्योतिरन्नादम् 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 अप्सु ज्योतिः प्रतिष्ठितम् अप्सु ज्योतिः प्रतिष्ठितम् अप्सु ज्योतिः प्रतिष्ठितम् ज्योतिष्यापः प्रतिष्ठिताः ज्योतिष्यापः प्रतिष्ठिताः ज्योतिष्यापः प्रतिष्ठिताः तदेतदन्नमन्ये प्रतिष्ठितम् तदेतदन्नमन्ये प्रतिष्ठितम् तदेतदन्नमन्ये प्रतिष्ठितम् स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतितिष्ठति स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतितिष्ठति स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतितिष्ठति अन्नवानन्नादो भवति अन्नवानन्नादो भवति अन्नवानन्नादो भवति महान् भवति प्रजया पशु
पशुभिर्ब्रह्मवर्चसेन महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या महान् कीर्त्या महान् कीर्त्या अन्नं बहुकुर्वीत अन्नं बहुकुर्वीत अन्नं बहुकुर्वीत तद्व्रतं तद्व्रतं पृथिवी वा अन्नं पृथिवी वा अन्नं पृथिवी वा अन्नं आकाशो नादः आकाशो नादः आकाशो नादः पृथिव्यामाकाशः प्रतिष्ठितः पृथिव्यामाकाशः प्रतिष्ठितः पृथिव्यामाकाशः प्रतिष्ठितः आकाशे पृथिवी प्रतिष्ठिता आकाशे पृथिवी प्रतिष्ठिता आकाशे पृथिवी प्रतिष्ठिता तदेतदन्नमन्ये प्रतिष्ठितम् तदेतदन्नमन्ये प्रतिष्ठितम् तदेतदन्नमन्ये प्रतिष्ठितम् स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतितिष्ठति स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतितिष्ठति स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतितिष्ठति अन्नवानन्नादो भवति अन्नवानन्नादो भवति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या महान् कीर्त्या महान् कीर्त्या न कञ्चन वसतौ प्रत्याचक्षीत न कञ्चन वसतौ प्रत्याचक्षीत न कञ्चन वसतौ प्रत्याचक्षीत तद्व्रतं तस्माद्यया कया च विधया बह्वन्नं प्राप्नुयात् तस्माद्यया कया च विधया बह्वन्नं प्राप्नुयात् तस्माद्यया कया च विधया बह्वन्नं प्राप्नुयात् आराध्यस्मा अन्नमित्याचक्षते आराध्यस्मा अन्नमित्याचक्षते आराध्यस्मा अन्नमित्याचक्षते एतद्वै मुखतो ओन्नगुं राद्धम् एतद्वै मुखतो ओन्नगुं राध्यम् एतद्वै मुखतो ओन्नगुं राध्यम् मुखतोऽस्मा अन्नगुं राध्यते मुखतोऽस्मा अन्नगुं राध्यते मुखतोऽस्मा अन्नगुं राध्यते एतद्वै मध्यतो ओन्नगुं राद्धम् एतद्वै मध्यतो ओन्नगुं राद्धम् एतद्वै मध्यतो ओन्नगुं राद्धम् मध्यतोऽस्मा अन्नगुं राध्यते
मध्यतोऽस्मा अन्नगुं राध्यते मध्यतोऽस्मा अन्नगुं राध्यते एतद्वा अन्ततो ओन्नगुं राद्धम् एतद्वा अन्ततो ओन्नगुं राद्धम् एतद्वा अन्ततो ओन्नगुं राद्धम् अन्ततोऽस्मा अन्नगुं राध्यते अन्ततोऽस्मा अन्नगुं राध्यते अन्ततोऽस्मा अन्नगुं राध्यते य एवं वेद य एवं वेद य एवं वेद क्षेम इति वाचि क्षेम इति वाचि क्षेम इति वाचि योगक्षेम इति प्राणापानयोः योगक्षेम इति प्राणापानयोः योगक्षेम इति प्राणापानयोः कर्मेति हस्तयोः कर्मेति हस्तयोः कर्मेति हस्तयोः गतिरिति पादयोः गतिरिति पादयोः गतिरिति पादयोः विमुक्तिरिति पायौ विमुक्तिरिति पायौ विमुक्तिरिति पायौ इति मानुषी समाज्ञाः इति मानुषी समाज्ञाः इति मानुषी समाज्ञाः अथ दैवीः अथ दैवीः अथ दैवीः तृप्तिरिति वृष्टौ तृप्तिरिति वृष्टौ तृप्तिरिति वृष्टौ बलमिति विद्युति बलमिति विद्युते बलमिति विद्युते यश इति पशुषु यश इति पशुषु यश इति पशुषु ज्योतिरिति नक्षत्रेषु ज्योतिरिति नक्षत्रेषु ज्योतिरिति नक्षत्रेषु प्रजातिरमृतमानन्द इत्युपस्थे प्रजातिरमृतमानन्द इत्युपस्थे प्रजातिरमृतमानन्द इत्युपस्थे सर्वमित्याकाशे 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 तत्प्रतिष्ठेत्युपासीत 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 प्रतिष्ठावान् भवति प्रतिष्ठावान् भवति प्रतिष्ठावान् भवति तन्मह इत्युपासीत तन्मह इत्युपासीत तन्मह इत्युपासीत महान् भवति महान् भवति महान् भवति तन्मन इत्युपासीत तन्मन इत्युपासीत तन्मन इत्युपासीत मानवान् भवति मानवान् भवति मानवान् भवति तन्नम इत्युपासीत तन्नम इत्युपासीत तन्नम इत्युपासीत नम्यन्ते एस्मै कामाः नम्यन्ते एस्मै कामाः नम्यन्ते एस्मै कामाः तद्ब्रह्मेत्युपासीत तद्ब्रह्मेत्युपासीत तद्ब्रह्मेत्युपासीत
ब्रह्मवान् भवति ब्रह्मवान् भवति ब्रह्मवान् भवति तद्ब्रह्मणः परिमर इत्युपासीत तद्ब्रह्मणः परिमर इत्युपासीत तद्ब्रह्मणः परिमर इत्युपासीत पर्येण म्रियन्ते द्विषन्तः सपत्नाः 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 पर्ये प्रिया भ्रातृव्याः पर्ये प्रिया भ्रातृव्याः पर्ये प्रिया भ्रातृव्याः स यश्चायं पुरुषे स यश्चायं पुरुषे स यश्चायं पुरुषे यश्चासावादित्ये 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 स एकः स एकः स एकः स य एवं वित् स य एवं वित् स य एवं वित् अस्माल्लोकात् प्रेत्य अस्माल्लोकात् प्रेत्य अस्माल्लोकात् प्रेत्य एतमन्नमयमात्मानमुपसङ्क्रम्य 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 एतं प्राणमयमात्मानमुपसङ्क्रम्य एतं प्राणमयमात्मानमुपसङ्क्रम्य एतं प्राणमयमात्मानमुपसङ्क्रम्य एतं मनोमयमात्मानमुपसङ्क्रम्य एतं मनोमयमात्मानमुपसङ्क्रम्य एतं मनोमयमात्मानमुपसङ्क्रम्य एतं विज्ञानमयमात्मानमुपसङ्क्रम्य एतं विज्ञानमयमात्मानमुपसङ्क्रम्य एतं विज्ञानमयमात्मानमुपसङ्क्रम्य एतमानन्दमयमात्मानमुपसङ्क्रम्य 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 इमान् लोकान् कामान्निकामरूप्यनुसञ्चरन् इमान् लोकान् कामान्निकामरूप्यनुसञ्चरन् इमान् लोकान् कामान्निकामरूप्यनुसञ्चरन् एतत्सामगायन्नास्ते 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 हा वो हा वो हा वो अहमन्नमहमन्नमहमन्नम् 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 अहमन्नादो ओहमन्नादो
ओहमन्नादः अहमन्नादो ओहमन्नादो ओहमन्नादः अहमन्नादो ओहमन्नादो ओहमन्नादः अहग्गश्लोककृदहग्गश्लोककृदहग्गश्लोककृत् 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 अहमस्मि प्रथमजा ऋतास्य अहमस्मि प्रथमजा ऋतास्य अहमस्मि प्रथमजा ऋतास्य पूर्वं देवेभ्यो अमृतस्य ना भाई पूर्वं देवेभ्यो अमृतस्य ना भाई पूर्वं देवेभ्यो अमृतस्य ना भाई यो मा ददाति स इदेव मा वाह यो मा ददाति स इदेव मा वाह यो मा ददाति स इदेव मा वाह अहमन्नमन्नमदन्तमात्मि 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 अहं विश्वं भुवनमभ्यभवाम् अहं विश्वं भुवनमभ्यभवाम् अहं विश्वं भुवनमभ्यभवाम् सुवर्णज्योतिः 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 य एवं वेद य एवं वेद य एवं वेद इत्युपनिषत् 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 सहना भवतु सहना भवतु सहना भवतु सहनौ भुनक्तु सहनौ भुनक्तु सहनौ भुनक्तु सह वीर्यङ्करवावहै सह वीर्यङ्करवावहै सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै तेजस्विनावधीतमस्तु मा विद्विषावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ